श्रीकृष्णाश्चगम् वसुधे वसुधम् देवम् कंसानूरमर्दनम् देवकी परमानन्दम् कृष्णम् जगद्गुरुम् अतिशपुष्पसङ्हासम् हारनूपरसोपितम् रत्नगङ्गनगेयूरम् कृष्णम् वन्दे जगद्गुरुम् कुडिलालघ संयुक्तम् पूर्णचन्द्रनिपानम् विलसत्कुण्डलधरम् कृष्णम् वन्दे जगद्गुरुम् मन्दारकन्द संयुक्तम् चारुहासम् चतुर्भुजम् पर्हतिपिञ्जाव सूडाङ्गम् कृष्णम् वन्दे जगद्गुरुम् उद्बुल्लपद्मभद्राक्षिम् नीलजीमुदसन्निभम् यादवानाम् शिरोरत्नम् कृष्णम् वन्दे जगद्गुरुम् रुक्मिणिकेलिसंयुक्तम् पीताम्बरसोपितम् अवाप्ततुलसीकन्तम् कृष्णम् वन्दे जगद्गुरुम् गोपिकानां कुस द्वन्द कुङ्कुमाङ्गितवक्षसम् श्रीनिगेदम् महेश्वासम् कृष्णम् वन्दे जगद्गुरुम् श्रीनिगेदम् कृष्णं कृष्णम् वन्दे जगद्गुरुम् श्रीवत्साङ्गमहोरस्तम् मनमाला विराजितिम् देवं कृष्णं कृष्णम् वन्दे जगद्गुरुम् कृष्णा अष्टगमिदं पुण्यं प्रधृत्य यः पडेत् कोटिजन्मकृतपापं कृतपापम् स्मरेण विनश्यति ॐ शुक्लाम् वरदरं विष्णुं सशिवर्णं सदुर्भुजम् प्रसन्नवदनं त्यागे सर्वविघ्नो वशान्तये श्रीमद्भगवद्गीते अध्यायम् ऐद् ॐ श्रीकृष्णाय परमात्मने नमः अध पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच संन्यासम् कर्म कृष्ण पुनर्योगं च शंससि यश्रेयये तयोरेकम् तन्मे ब्रूहि सुनिश्चितम् श्रीभहवानुवाच संन्यासः कर्म योगस्य निःश्रेयसगरावुपौ तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते ज्ञेय सन्नित्य सन्न्यासी यो न द्वेष्टी न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुगम् पन्दात् प्रमुच्यते साङ्ग्य योगौ पृथग् बाला प्रवदन्तीन पण्डिताः सम्य उभयोर्विन्ददे फलम् यत् साङ्ख्यैः प्राप्यते स्थानम् तद्योघैरभिगम्यते एकम् साङ्ख्यम् च योगम् च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो योगयुक्तो मुनर्ब्रह्म न शिरेणादिकच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः जी सर्वभूतात्मा भूतात्मा कुर्वन्नभि न लिप्यते नैव किञ्चित् करोमि युक्तो मन्ये ददद्भवेत् पश्यन् शृण्वन् स्पृशन् जिक्रन् अश्नन् कच्छन् स्वफन् स्वशन् प्रलभन् विसृजन् गृह्णन् उन्मिषन् न मे इन्द्रियाणीन्द्रियार्देशो वर्दन्द इति तारयन् यादाय कर्माणि सङ्गम् त्यक्त्वा करोदि यः लिप्यतेन स पापेन पद्मभद्रमिवाम्पसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गम् त्यक्त्वा युक्तः कर्म बलम् त्यक्त्वा शान्तिमाप्नोति नैष्टिकी வணக்கம் எனது பெயர் பத்மேஸ்வர் எனது பதிவு முன்னூத்தி மூன்று இங்கு அமர்ந்திருக்கும் ஆண்டோர்களுக்கும் சான்றோர்களுக்கும் குருவருள் ஒரு ஆன்மீகமயத்திற்கும் எனது மாலை வணக்கம் இங்கு நான் பாட வந்திருக்கும் ஸ்லோகம் ஸ்ரீ சுதர்சன அஷ்டகம் श्री प्रतिपटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानधारण जगतवस्थानकारण अवस्थानकारण निखिल दुष्कर्म कर्षण निकमषद्धर्मधर्षण जय जय श्री जय जय श्री सुधर्शन शुभजगद्रूपमण्डन सतमतब्रह्मबन्धित सतपतब्रह्मनन्धित प्रक्षित पततहिलक्षित जय जय श्री सुधर्षणा जय जय श्री सुधर्षण स्फुटिज्झालपिञ्जर पृथुतरद्बालपञ्जर परिमितप्रज्ञदुर्ग्रह प्रहरणन्धित परिजनत्राणपण्डित जय जय श्री सुधर्शना जय जय श्री सुदर्शना निजपतप्रीतसद्गुण निरुपतिस्पीटसद्गुण निकमनिर्भ्यूढ वैभव निजपरभ्यूहवैभव हरिहयद्वेषिधारण हरिपुरप्लोक्षकारण जय जय श्री जय जय श्री

स्थिरमहायन्द्रतन्ध्रिता दृढधया इन्द्रतन्धृता जय जय श्री जय जय श्री सुदर्शना महितसंपत्सटक्षर विहितसंपत्सटक्षर षटर चक्रप्रतिष्ठिता सकलतत्त्वप्रतिष्ठिता जय जय श्री जय जय श्री भुवननेत्रत्रयीमय स्ववर्णतेजस्त्रयिमय निरवतिस्वाद चिन्मय निखिलशक्ते जगन्मय अमितबिश्वक्रियामय स्ववर्णतेजस्त्रयिमय जय जय श्री सुधर्शना जय जय श्री सुधर्शना तुषदुष्कमितं प्रभूतसारं पठतां वेङ्कटनायकप्रणीतम् पि मनोरथः प्रताबण्णः विषन्येते रताङ्गपान्यदुर्यगुप्तः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः ॐ शान्ति शान्ति शान्तिः हरे कृष्ण வணக்கம் என் பெயர் யாதவி நான் வந்து இப்ப வந்து ஆண்டாள் வந்து கிருஷ்ணருக்கான இருந்து நான் போறேன் மார்கழி திங்கள் நிறைந்த நன்னாளால் நீராட பொதுவீர் பொதுமினோ நேரிலையில் சீர்மர்கும் ஆய்ப்பாடி செல்வச் சிறுமீர்கள் கூர்வேல் கொடுந்துளான் நந்தகோபன் குமரன் ஏராந்த கன்னி யசோத இளஞ்சிங்கம் கார்மேனி செங்கன் கதிர்மதியம் போல்முகத்தான் நாராயணனே நமக்கே பறை தருவான் பாரோர் புகழ படிந்தேலோர் எம்பாவாய் வையத்து வாழ்வீர்கள் நாமும் நம் பாவைக்கு நெய்யும் செய்யும் கிருசிகள் கேளீரோ பார்க்கடலுள் நெய்யுண்ணும் பாலுண்ணும் நாற்காலே நீராடி மையிட்டெழுதும் மலரிட்டு நாம் முடியும் செய்யாதனை செய்யும் தீக்குருளை சென்றோதும் ஐயமும் பிச்சையும் ஆந்தனையும் கை காட்டி உயுமார் என்றென்னு உகந்தேள் உகந்தேலோர் எம்பாவாய் ஓங்கி உலகலந்த உத்தமன் பேர்பாடி நாங்கள் நம்பாவைக்கு சாட்டிறே நாடினாள் தீங்கின்றி நாடெல்லாம் திங்கள் மும்மாறி பெய்து ஓங்கு பெறும் ஜன்னலூடு கயிலு பூங்குவரை போதில் பொறிவந்து கண்படுப்ப தேங்காதே புக்கிருந்து சீத்த மொழி பற்றி வாங்க குடல் வள்ளல் வல்லல் பெரும்பசிக்கல் நீங்காத செல்லம் நிறைந்தேளோ ரெம்பாவாய் ஆலிமலை கண்ணா நீ கைகறவில் ஆழியுள் புக்கு முகர்ந்து கொடார் தேறி ஊழி முதல்வன் உருவம் போல் மேகருத்து பாலியன் தோளுடையன் பத்மநாபன் கையில் ஆலிபோல் மின்னி வளம்புரி போல் நின்றதிர்ந்து தாராதே சாரங்க முதைத்த சலமனை போல் வாழ உலகினில் பெய்திடாய் நாங்களும் மார்கழி நீராட மகிழ்ந்தேலோர் எம்பாவாய் மாயனை மண்ணு வடமதுரை மைந்தனை தூய பெருநீர் எமுனை துறைவனை ஆயர் குடலின் தோன்றும் மணிவிளக்கை தாயினை குடவிளக்கம் செய்வ செய்த தாமோதரனை தூயோமாய் வந்து நாம் தூமல தூய் வாயினால் பாடி மனதினால் சிந்திக்க ஓய பிழையும் பூதருவான் நின்றனவும் தூசாகும் செப்பேலோர் எம்பாவாய் வசு தேவம் சுதம் தேவம் கம்சானூரமர்த்தனம் தேவகி பரமானந்தம் கிருஷ்ணம் வந்தே ஜகத்குரும் வசு தேவம் சுதம் தேவம் कंस चानूरमर्तनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अशती पुष्पशङ्काशं कार नूपुर शूभितं रत्नकङ्गन हेल्युतं कृष्णं वन्दे जगद्गुरुम् अशति पुष्पशङ्काशं हार नूपुरशोभि कृष्णं वन्दे जगद्गुरुं कुडिलालघु संयुग्धं पूर्णचन्द्र नीलसद्गुण्डलधनं कृष्णं वन्दे जगद्गुरुं कुडिलालघु

जं बर्हिभिञ्जाकं कृष्णं वन्दे जगद्गुरुं पद्मभद्राक्षं नीलजीवितसन्निभं याद्वानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुम् उद्बुल्लभ पद्मभद्राक्षं नीलजीवितसन्निभं याद्वानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणि पीताम्बर शुशुवितम् अवाब्ध धुलसी गन्धं कृष्णं वन्दे जगद्गुरुं रुक्मिके संयुग्धम् पीताम्बर शुशुवितम् अवाब्ध धुलसी गन्ध कृष्णं वन्दे जगद्गुरुं गोपिकानां कुशद्वन्धकुङ्गुमागिदवंशं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं गोपिकानां குஷத்ன்ப குசம் மகேஷ் வாசம் ஜகத் கிருஷ்ணாஷ்டம் புண்ணருஷன் வினய்சதினம் இது புண்ணியம் பிர்த்தருக்தய யடே கோட்டிஷன்ம கபம் ஸ்மரேன நன்றி அனைவருக்கும் வணக்கம் என் பெயர் காமஹர்ஷி பதிவு எண் முன்னூத்தி பதிமூன்று கிருஷ்ண அஷ்டகம் அஹ் ஸ்லோகம் சொல்ல போறேன் சுத்தம் தேவம் கம்சானுரம பரமானந்தம் கிருஷ்ணம் வந்தே ஜகத் குரும் हटसि पुष्पसङ्काशम् हारणुपुरशोभितम् रत्नकङ्कणकेयूरम् कृष्णं वन्दे जगद्गुरुम् कुटिलालगसंयुक्तम् पूर्णचन्द्रनिबाणनं विलसत्कुण्डलातरम् कृष्णं वन्दे जगद्गुरु मन्तारकन्त संयुक्तम् चारुहासं चतुर्भुजम् पर्हि पिञ्चावचूडाङ्गम् कृष्णं वन्दे जगद्गुरुम् उत्पुल्लपद्मपद्राक्षम् नीलजीमुत यातवानां शिरोरत्नम् कृष्णं वन्दे जगद्गुरुम् रुक्मिनीकेलिसंयुक्त भीताम्बरशुशोभगम् आवाप्ततुलसीकन्दम् कृष्णं वन्दे जगद्गुरुम् गोपिकानां कुतत्वं त्व ुमाङ्गित प्रक्षसम् श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुम् श्रीवत्साङ्गम् महोरस्कम् वनमाला विराजितम् शङ्खचक्रतरम् देवम् कृष्णं वन्दे जगद्गुरुम् हरे कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे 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 कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे हरे अत योग है अर्जुन उवाच संसकर्मण कृष्ण पुनर्योगशी

पुनर्योगम् च शंसी यश्रेयरेतयोरेकम् तन्मे ब्रूणि सुनिश्चितम् ज्ञेयसन्नित्यसन्न्यासी यो नद्वेष्टि न काङ्क्षसी निर्बन्धोति महाबाहो सुखम् बन्धात्रमुच्यते साङ्ख्ययोगौ पृथक् बालाः प्रवतन्ति न पण्डिताः एकमप्यास्ति तत्सम्य उपयो विन्द्यते फलम् यस्याम् तैः प्राप्यते स्थानम् तत्तो वैरविकम्यते एकम् साङ्ख्यम् च योगम् च य पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म असिरेनाधिगच्छति योग युक्त विशुद्धात्मा विजिदात्मा जितेन्द्रिय सर्वभूता प्रबुद्धात्मा कुरपि न लिभ्य नीति युक्त मे तत्वित पश्य शिण्वन स्पृशन जिग्र अच्छन कच्छन स्वभं स्वसन प्रलभन विसृजन कृष्णन उन्मिषण ఇంద్రియానింద్రియాదో వర్ధంతి ధారయన్ బ్రహ్మ కర్మాణి శక్సుద్ధే యుమఫల త్యక్ శాంతిమానోతి నైష్కీం అయుక్తకామకారేణో నిపధ్య సర్వకర్మాణి మనసా సంన్యూ పురే దేహి नैव कुर्वन्न कालयन् न कालयन कर्तृत्वम् न कर्माणि योग्यस्य श्रुतप्रभुः ॐ तत्सति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे सन्न्यासयोगो नाम पञ्चमोऽध्यायः ஹரிஹி ஓம் ஸ்ரீ குரு பியோ நம ஓம் என் பெயர் சாய் சிவானி ஒன்பது வயது முன்னூத்தி ஒன்னு ஸ்ரீரங்கநாதாஷ்டம் ஆனந்த ரூபே இஜபோத ரூபே രൂപേ രൂപേ ൂപതിമൂർത്തിശാകൂപണേ ശ്രീരംഗേധീരേ കരുണാവിലോ മനാരമൂളെ ഋതസാര സേലേ ദൈതാലോകലീല ശ്രീരങ്കീലേ നമ താമനോമ ലക്ഷ്മി നിവാസേ ജഗതാം നിവാസേ ம வாசி ரவிபிம்பிவாசே குனவிரந்தவாசிங் தமதன் மனோமதிவந்த ஜகதேகவந்த முகுந்தவந்தே சுரநாடுவந்தேசாதிவந்தே சன்காதிவந்தே ஸ்ரீரங்கவந்தே தம்தான் மனோமே ப்ரமாதிருடாதிஜே ஜே சுஜராஜே தைலோக்கிலராஜே ஸ்ரீ ரங்க ரம்தான் மனோமே அமோக முத்திரே பரிபூர்ணமுத்திரி நித்திர சசமுத்திரித் தைக பத்திரே ஜே நித்திரே ஸ்ரீ ரங்கபத்திரே ரம்தான் மனோமே சச்சித்தாயி பேந்த சா

அம்மா நா கொஞ்சம் பகவத் சொல்றேன் திருஷ்டாஸ்டாச்சர்மேத்ரே குருக்ஷேத்ரே சமவேதாயுசவ மாமகா பாண்டபிம குருவது சஞ்சய சஞ்சயாச்ச దృష్ట పాండవాణి వ్యూఢం దుర్యోధనస్తా ఆచార్యముప సంగమ్య సాదానమ్రవీ పచ్చైదా పాండూపుత్రుడా శిష్యేణీమీ గురుభ్యో నమ హరి జ్ఞాన సదృశం पवित्रमिह विद्यते तत् स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानम् तत्परस् ज्ञानम् लब्ध्वा पराम् शान्तिम् अचिरेनाधिगच्छति उद्धरेदात्मनात्मानम् नात्मानमवसाधयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः इदम् शरीरम् कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तम् प्राहुः क्षेत्रज्ञ इति तद्विदः सत्त्वम् रजस्तम इति गुणाः प्रकृतिः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फल हेतुर्भूः मा युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः काम हले फले सक्तो निबध्यते तस्मादसक्तः सततम् कार्यं कर्म असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् अद्वेष्टा सर्वभूतानाम् मैत्रः करुण एव च निर्ममो निरहङ्कारः तमदुःखसुखक्षमि सन्तुष्ट सततम् योगि यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः योमद्भक्तः स मे प्रियः अनुद्वेगकरम् वाक्यम् सत्यम् प्रियहितम् च यत् स्वाध्यायाभ्यसनम् चैव वाङ्मयम् तप उच्यते त्रिविधम् नरकस्येदम् द्वारम् नाशनमात्मनः कामः क्रोधस्तता लोभः तस्मादेतत्र यं त्यजेत् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानम् विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् पुरुषस्तपरः पार्थ भक्त्या लभ्यस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदम् ततम् मन्मना भव मद्भक्तः मद्याजी माम् नमस्कुरु मामेवैष्यसि युक्वैवम् आत्मानम् मत्परायणः सर्वधर्मान् परित्यज्य मामेकम् शरणम् व्रज अहम् त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः पत्रम् पुष्पम् फलम् तोयम् यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः ब्रह्मार्पणम् ब्रह्म हविः ब्रह्माग्नौ ब्रह्म नाहुतम् ब्रह्म तेन गन्तव्यम् ब्रह्म कर्मसमाधिना यत्करोषि यदश्नासि यज्जुहोषी ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्वमदर्पणम् अहमात्माबुडाकेश सर्वभूताशयस्थितः अहमादिश्च मद्यम् च भूतानामन्त एव च पश्य मेपार्थरूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि प्राणावर्णाकृतीनि नाना च अहम् वैश्वानरो भूत्वा प्राणिनाम् देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नम् च यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदा स्नानम् सृजाम्यहम् परित्राणाय साधूनाम् विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे धन्यवादः कृष्णम् विष्णुम् चीदनम् माधवम् मधुसूदनम् कृष्णं विष्णुं சீதனம் மாதவம் மதுசூதனம் கோவிந்தம் गोविंदம் गोविंदம் ஸ்ரீராமம் गोविंदம் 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 ஸ்ரீராமம் ராமம் ராமம் रघुபதி ஸ்ரீராமம் ராமம் रघुபதி ராமம் ராமம் रघुபதி कृष्णं विष्णुं सीदनं माधवं मधुसूदनं गोविन्दं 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 श्रीरामं रामं रामं रघुवती रामं नामं रघुवति रामं रामं रघुवती रामं रामं रघुवति कृष्णं विष्णुं सीदनम् माधवं मधुसूगण